महाभारतम् कीचकस्य विजृम्भणम्। पञ्च पाण्डवाः द्रौपदी च विराटस्य आस्थाने वसन्तः अज्ञातवासस्य दिनानि यापयन्तः आसन्। धर्मराजः द्यूतात् प्राप्तं धनं सहोदरेभ्यः यच्छति स्म। भीमः रुचिकराणि भक्ष्याणि सज्जीकृत्य अन्येभ्यः ददाति स्म। अर्जुनः अन्तःपुरे प्राप्तानि वस्त्राणि इतरेभ्यः यच्छति स्म। सहदेवः क्षीरदध्यादीनि अन्येभ्यः ददाति स्म। अश्वपोषणं दृष्ट्वा सन्तुष्टः राजा यत् उपायनादिकं यच्छति स्म तत् अन्येभ्यः ददाति स्म नकुलः। द्रौपदी सर्वदा अपि पतीनां योगक्षेमचिन्तनं करोति स्म। एवं ते परस्परहितं चिन्तयन्तः दिनानि यापयन्तः आसन्। वयम् अत्र स्मः इति वार्ता यदि दुर्योधनादिभिः ज्ञायते तर्हि कष्टं स्यात् इति सर्वे अपि चिन्ताक्रान्ताः आसन्। एवम् एव 4 मासाः अतीताः। मत्स्यदेशे ब्रह्मोत्सवसमयः आसन्नः। उत्सवनिमित्तं विविधेभ्यः देशेभ्यः मल्लाः आगताः। विराटराजः मल्लयुद्धप्रियः आसीत्। अतः सः मल्लानां निमित्तं विशेषव्यवस्थां कृतवान् आसीत्। स्पर्धायां भागग्रहणे सर्वे मल्लाः महता उत्साहेन आसन्। एवम् आगतेषु मल्लेषु जीमूतवाहनः अपि अन्यतमः। सः सर्वान् मल्लान् युद्धार्थं निमन्त्रयति स्म। सर्वे मल्लाः तेन सह युद्धात् भीताः भवन्ति स्म। अतः विराटः पाकशालायां स्थितं भीमम् आहूय सूचितवान् यत् भवता जीमूतवाहनेन सह युद्धं करणीयम् इति। राज्ञः आज्ञा न तिरस्करणीया इति चिन्तयित्वा भीमः एतत् कार्यम् अङ्गीकृतवान्। भीमः जीमूतवाहनः च मदगजौ इव युद्धम् आरब्धवन्तौ। अतिभीकरं तयोः युद्धं प्रेक्षकाः महता सन्तोषेण दृष्टवन्तः। भीमः जीमूतवाहनम् उन्नीय पाञ्चालिकाम् इव भ्रामितवान् यत् तद्दृष्ट्वा जनाः नितराम् आनन्दिताः। अन्ते भीमः जीमूतवाहनं भूमौ पातयित्वा मारितवान्। जीमूतवाहनं जितवते भीमाय विराटः बहूनि उपायनानि दत्तवान्। भीमस्य शक्तिसामर्थ्यादिकं दृष्टवान् विराटः तं न केवलं मल्लैः सह युद्धार्थम् अपि तु सिंहगजादिभिः सह युद्धार्थम् अपि प्रेरितवान्। भीमः तु सर्वैः सह लीलया युद्धं करोति स्म। एतत् दृष्ट्वा विराटः सन्तुष्टः जातः। युद्धं द्रष्टुम् अन्तःपुरस्त्रियः अपि आगच्छन्ति स्म। अर्जुनः गाननर्तकादिषु अन्तःपुरस्त्रीः शिक्ष्यं तासां द्वारा राज्ञः पुरतः नर्तनादिकं कारयित्वा उपायनानि प्राप्नोति स्म। दुष्टान् अश्वान् निगृह्णन् नकुलः राजतः विविधानि उपायनानि प्राप्नोति स्म। सहदेवः अपि चिकित्सादिभिः पशून् रक्षन् राजतः उपायनानि प्राप्नोति स्म। पतयः राजनिमित्तं परिश्रमं यत् कुर्वन्ति तद्दृष्ट्वा द्रौपदी परितपति स्म। पाण्डवानाम् अज्ञातवासः समाप्तप्रायः आसीत्। तदभ्यन्तरे सिंहबलनामकस्य कीचकस्य वक्रदृष्टिः द्रौपद्यां पतिता। कीचकः विराटस्य श्यालः सेनाधिपतिः अपि आसीत् सः। सुदेष्णायाः गृहे द्रौपदीं दृष्ट्वा मोहपरवशः सः भगिनीम् उद्दिश्य
इतः पूर्वं मया एतादृशी कदापि न दृष्टा। एतस्याः लावण्यं मां बाधते। का एषा? गन्धर्वकुलजाता इव स्थिता एषा कुतः आगता? अपूर्वसौन्दर्याः एतस्याः द्वारा कार्यं कार्यते यत् तत् किम् उचितम्? एषा यदि मम गृहम् आगच्छेत् तर्हि एतां देवताम् इव पूजयेयम् इति उक्तवान्। सुदेष्णायाः अनुज्ञां प्राप्य ततः निर्गतः सः एकान्ते स्थितां द्रौपदीम् उद्दिश्य स्वस्य मनसः इच्छां निवेदितवान्। द्रौपदी तम् उक्तवती, एतादृशं वचनं सर्वथा अयुक्तम्। अहं परनारी, मयि भवतः आसक्तिः न शोभते इति। मां निराकरोति चेत् भवत्या अनन्तरकाले पश्चात्तापः अनुभोक्तव्यः स्यात्। देशस्य राज्ञः च उत्तराधिकारी अहम् एव। रूपेण यौवनेन च मत्समानाः अन्यः कोऽपि नास्ति लोके। एतादृशः अहं यया भवत्याः दासः करणीयः सा भवती किमर्थं भोगादिभिः वञ्चिता सती दासी इव अत्र कार्यं करोति इति उक्तवान् कीचकः। तदा द्रौपदी कोपेन, मद्विषयकः मोहः यदि भवता न परित्यज्यते तर्हि भवतः प्राणानां हानिः स्यात्। मम पतयः पञ्चगन्धर्वाः अहोरात्रं मम रक्षणे जागरूकाः भवन्ति इत्येतद् भवता ज्ञातम् एव स्यात्। भवान् पीडयन् अस्ति इत्येतत् यदि तैः ज्ञायेत तर्हि भवता मृत्युः आलिङ्गनीयः भवेत् इति उक्तवती। द्रौपद्याः एतत् वचनं श्रुत्वा अपि कीचकः किञ्चिदपि भीतः न जातः। द्रौपदी विषयकः तदीयः मोहः क्षणे क्षणे वर्धमानः आसीत्। अतः सः सुदेष्णायाः समीपं गत्वा, यदि सैरन्ध्री मया न प्राप्येत तर्हि अहं प्राणैः वियुक्तः भवेयम्। बहुधा प्रार्थिता अपि सा मयि अनुरक्ता न जाता इति उक्तवान्। अग्रजस्य स्थितिं दृष्ट्वा नितरां खिन्ना सुदेष्णा, सैरिन्ध्री माम् आश्रितवती अस्ति, तस्याः रक्षणं मम कर्तव्यम्। पञ्चगन्धर्वाः तां सदा रक्षन्ति इति मया पूर्वम् एव सूचितम् अस्ति। सैरन्ध्रीविषयकमोहस्य कारणतः प्राणापायस्थितेः स्वागतीकरणम् अयुक्तम्। अतः त्यजतु मोहम् इति बोधितवती। गन्धर्वाः सहस्राधिकाः अपि मम केशमपि कम्पयितुं न अर्हन्ति। एवं स्थिते पाञ्चानां विषये मया किमर्थं चिन्तनीयम्? पतिव्रता अपि सुन्दरे मयि अनुरक्ता स्यात् एव। सैरन्ध्री यदि मम ऐश्वर्यं पश्येत् तर्हि अवश्यं मद्वशा भवेत्। कथमपि तां मदनुकूलं विधाय मां रक्षतु इति एवं भगिनीं बहुधा प्रार्थितवान् कीचकः। अये दुष्ट, अस्थाने अनुरक्तः भवान् माम् अपि अत्र सहभागिनीं कर्तुम् इच्छति किम्? भवतः पापं न केवलं भवत्कुलम् अपि तु माम् अपि नाशयेत्। भवान् मम अनुजः इत्यतः सकृत्तु साहाय्यं करिष्यामि। इदानीं गृहं गत्वा भवान् सोमरसं विविधभक्ष्याणि च सज्जीकारयतु। तेषाम् आनयनार्थम् अहं सैरन्ध्रीं प्रेषयिष्यामि। तदा तत्र यथोचितं व्यवस्थां कृत्वा तस्याः वशीकरणं चिन्तयतु इति उक्तवती सुदेष्णा। कीचकः झटिति गृहं गत्वा सुदेष्णायाः वचनस्य अनुगुणं सर्वं सज्जीकृत्य द्रौपदीं प्रतीक्षमाणः स्थितवान्। तस्मिन् एव समये सुदेष्णा द्रौपदीम् आदिष्टवती। सैरन्ध्री, महती पिपासा मम,
अतः भवती कीचकस्य गृहं गत्वा पानार्थं किमपि आनयतु इति। आर्ये, अहं तत्र गन्तुं न अर्हामि। सः मोहान्धकारेण आवृतः अस्ति इति भवती जानीयात् एव। यदि अहं गच्छेयं तर्हि अहितकरं किमपि तत्र प्रवर्तेत। अतः भवती एतदर्थम् अन्यां परिचारिकां प्रेषयतु इति उक्तवती द्रौपदी। मम आदेशानुगुणं सोमरसम् आनेतुं गतां भवतीं सः किं वा कुर्यात्। अतः भवती निश्चिन्ततया गत्वा सोमरसम् आनयतु इति उक्त्वा सुदेष्णा द्रौपद्याः हस्ते एकं सुवर्णपात्रं दत्तवती। अनन्यगतिकया द्रौपदी सुवर्णपात्रं गृहीत्वा कीचकस्य गृहं गतवती। तां दृष्ट्वा महता सन्तोषेण सुन्दरी, स्वागतं भवत्याः। प्राणेश्वर्याः भवत्याः आगमनात् मम भवनं पवित्रं जातम्। राजयोग्यानि वस्त्राणि धृत्वा रत्नाभरणादिभिः आत्मानम् अलङ्कृत्य मम अभीष्टं पूरयित्वा सुखेन अत्र वसतु भवती इति उक्तवान्। सोमरसम् आनयतु इति आदिश्य राज्ञी मां प्रेषितवती अस्ति। महती पिपासा तस्याः, अतः अविलम्बेन सोमरसं ददातु कृपया इति उक्तवती द्रौपदी। सोमरसम् अहम् अन्यद्वारा प्रेषयिष्यामि, अतः अलं चिन्तय इति वदन् कीचकः अग्रे आगत्य द्रौपद्याः हस्तं गृहीतवान्। एतस्मात् दिग्भ्रान्ता द्रौपदी बलात् तं पातयित्वा धावन्ती आगत्य विराटस्य सभां प्रविष्टवती। कीचकः अपि ताम् अनुसृत्य धावन् आगत्य सर्वेषु पश्यत्सु एव तस्याः केशपाशं गृहीत्वा तां स्थगितवान्। एतद्दुराक्रमणं दृष्टवन्तौ तत्रत्यौ धर्मराजः भीमश्चापि कीचकः मारणीयः एव इति चिन्तयन् भीमः कोपेन उद्विग्नः जातः। तस्य नेत्रे रक्ते जाते, शरीरात् स्वेदधारा निर्गता। पुरतः स्थितं वृक्षम् उन्मूलयितुं सः उद्युक्तः। तदा धर्मराजः पादाङ्गुष्ठेन भीमस्य पादं स्पृष्टवान्। आये, पाकार्थं काष्ठानि आवश्यकानि चेत् एषः वृक्षः किमर्थं छेत्तव्यः? अन्ये बहवः वृक्षाः सन्ति एव, तेषाम् उपयोगं करोतु तावत् इति सूचितवान्। अत्रान्तरे द्रौपदी पतीनाम् असहायकताम् अवगच्छन्ती तान् क्रोधेन दृष्ट्वा विराटम् उद्दिश्य, एतेन नीचेन क्रियमाणं मम अपमाननं दृष्ट्वा अपि मम पतयः विवशाः सन्तः मौनेन सन्ति, मां न रक्षन्तः सन्ति ते। सर्वरक्षकः भवान् अपि एतं मानभङ्गप्रयत्नं दृष्ट्वा अपि मौनेन तिष्ठति यत् तत् किम् उचितम् इति उक्त्वा सभासदः उद्दिश्य, कीचकस्य राज्ञः च इव भवताम् अपि धर्मे उपेक्षा अस्ति किम् इति पृष्टवती। तदा विराटः, अम्ब, भवत्याः कीचकस्य च वैमनस्यस्य कारणं किम् इति अहं न जानामि। एवं स्थिते एतद्विषये कथं वा धर्मनिर्णयं कुर्याम् इति पृष्टवान्। धर्मराजः द्रौपदीम् उद्दिश्य, भद्रे, कोलाहलं किमपि अकृत्वा अन्तःपुरं गच्छतु भवती। भवत्याः पतयः मौनेन सन्ति यत् तस्य किमपि कारणं स्यात् एव। देशकालादिकम् अज्ञातवती इव भवती दुःखेन किमर्थम् अत्र विलपति? अपमानितवन्तं दुष्टं भवत्याः पतयः यथा योग्यं दण्डयिष्यन्ति, अतः अलं चिन्तया इति उक्तवान्। द्रौपदी ततः प्रस्थाय अन्तःपुरं गत्वा विकीर्णकेशा सती विलपन्ती स्थितवती। तस्याः तां स्थितिं दृष्ट्वा सुदेष्णा पृष्टवती, मालिनी,
कः भवत्याः क्लेशं जनितवान् इति। भवती सोमरसस्य आनयनार्थं मां कीचकभवनं प्रति प्रेषितवती। तत्र सः दुष्टः मां पीडयित्वा राजसभायाम् अपमाननं कृतवान्। एतत् दृष्ट्वा ये कोपं प्राप्तवन्तः ते एव तं दण्डयिष्यन्ति इति उक्तवती दुःखप्राप्ता द्रौपदी। वस्तुतः सा निर्णीतवती आसीत् यत् कीचकः मारणीयः एव इति। अतः सा रात्रौ भीमसमीपं गतवती। भीमः गाढनिद्रायां निलीनः आसीत्। द्रौपदी तम् उत्थापयन्ती, अये, मृतः इव एवं पतितः अस्ति खलु भवान्? यः जीवति सः राजसभायां जातं पत्न्याः अवमाननं दृष्ट्वा अपि मौनेन न तिष्ठति। उत्तिष्ठतु तावत् इति उक्तवती। भीमः झटिति शय्यातः उत्थाय, किमिदं? किमर्थम् असमये अत्र आगतं भवत्या? मया किमपि करणीयं यदि स्यात् तर्हि तत् उक्त्वा शीघ्रम् इतः निर्गच्छतु तावत् इति उक्तवान्। सर्वं जानन् अपि किमर्थम् एवं वदति भवान्? भवतः अग्रजः द्यूतरतः आसीत् इत्यतः मम एषा दुर्गतिः। मया विराटपत्न्याः सेवा क्रियमाणः अस्ति यत् तस्य कारणतः एव कीचकः माम् अपमानयितुम् उद्युक्तः जातः। कार्यं कुर्वत्याः मम हस्तयोः रूक्षतां पश्यतु तावत् इति वदन्ती द्रौपदी स्वस्य हस्तौ प्रदर्शितवती। तदा भीमः, सः दुष्टः कीचकः राजसभायां यदा भवत्याः केशपाशे हस्तं प्रसारितवान् आसीत् तदा एव मया निर्णीतम् आसीत् यत् एषः मारणीयः इति। किन्तु अग्रजः मां निवारितवान्। वस्तुतः द्यूतदिने एव मया दुर्योधन, कर्ण, शकुनि, दुःशासनादयः न मारिताः यत् तत् एव महते दोषाय। अलम् अधिकचिन्तया तानि दिनानि प्रायः दूरे न सन्ति येषु भवती महाराज्ञी भवेत् इति उक्तवान्। एतत् दुःखं मया सोढुं न शक्यते। महाराज्ञी त्वं दूरे तिष्ठतु नाम मम मानरक्षणं कथम् इति आदौ चिन्तयतु भवान्। प्रवृत्तस्य अपमानस्य प्रतीकारः कथम् इति चिन्तयतु। मम सौन्दर्यं सर्वेषु मोहं जनयति। अतः एव कीचकः अविवेकेन व्यवहरन् अस्ति। मम पतयः गन्धर्वाः भवन्तं मारयेयुः इति अहं तं सूचितवान्। किन्तु सः तस्मिन् वचने अनादरं प्रकटितवान्। सुदेष्णा तस्य साहाय्यम् आचरति। अतः एव सा सोमरसस्य आनयनार्थं मां प्रेषितवती। सः दुष्टः तत्र मां ग्रहीतुम् आगतः। भीता अहं पलाय्य राजसभाम् आगतवती। निर्मर्यादः सः राजसभायाम् एव मम हस्तं प्रसारितवान्। यदि भवान् तस्य दुष्टस्य शिरः न चूर्णीकरिष्यति तर्हि अहं विषपानेन आत्महत्यां करिष्यामि इति वदन्ती रुदती अश्रूणि स्रावितवती। भीमः तस्याः सान्त्वनं कुर्वन् तस्याः अश्रूणि मार्जयित्वा, भामिनि, यथा भवत्या इष्यते तथा तम् अहं मारयिष्यामि। तदर्थं भवत्या साहाय्यं करणीयम्। रोदनं परित्यज्य मन्दहासपूर्वकं तस्य भवनं प्रति गन्तव्यं भवता। भवतः आशां पूरयिष्यामि। नृत्यशालायां दिने नर्तनगानादिकं प्रचलति, किन्तु रात्रौ सा रिक्ता भवति। तत्र मञ्चः अपि अस्ति। भवान् रात्रौ तत्र आगच्छतु इति भवती तं वदतु। अन्यः कोऽपि यथा न जानीयात् तथा कीचकं संहरिष्यामि अहम् इति उक्तवान्। एवं मन्त्रालोचनं कुर्वन्तौ तौ तां रात्रिं यापितवन्तौ। अनुवर्तते।